मेरे लिए बैंकिंग हमेशा से चैलेंज रहा है। मैं तो अपने भाइयों को ही भेज देती थी बैंक मेरा काम करवाने के लिए। और जब कहीं पैसों की जरूरत हो तो हमेशा किसी का साथ रहना जरूरी हो जाता था। लेकिन जब से यूनियन बैंक ऑफ इंडिया में अकाउंट एक्टिवेट कराया है, अपनी बैंकिंग मैं खुद करती हूँ, यूनियन स्पर्श डेबिट कार्ड के साथ। इसका खास डिजाइन, जैसे कि साइड में नॉच और लेटर यू जो कि ब्रेल में एम्बॉस किया गया है, हमेशा मुझे बैंकिंग के करीब रखता है। इसकी एक खास बात बताऊं? इसमें है अपनेपन का स्पर्श। अपनेपन का स्पर्श। नमः सर्वेभ्यः, अहं पल्लवी मिश्रा अस्मि। अस्माकं विशेष कार्यक्रमे भवतां स्वागतं करोमि। सहयोगेन निर्माणम् एकः सकारात्मक समावेशी च समाजः। अद्यतन कार्यक्रमस्य अस्माकं माननीय अतिथि अस्ति श्रीमान अनुपम दीक्षित महोदय। अस्माकम् अतिथि हार्दं स्वागतं कुर्मः। सः समाजे सहयोगस्य महत्त्वं विशदीकर्तुम् अत्र आगतः अस्ति। तस्य अनुभवः अस्मान् प्रेरयति, अतः वयं तस्य विचारान् श्रोतुम् उत्सुकाः स्मः। श्रीमान अनुपम दीक्षित महोदय, भवतः स्वागतं कृत्वा वयम् अत्यन्तं प्रसन्नाः स्मः। कृपया अस्माकं श्रोताभ्यः किञ्चित् उपदेशं ददातु। भवतः मतं किं? समावेशी च सकारात्मकः समाजः कथं परिभाष्यते? सर्वप्रथम भवतः धन्यवादं यत् माम् अस्मिन्नेव मञ्चे समावेशनस्य विषये मम दृष्टिकोणं प्रदर्शयितुम् अवसरं दत्तवन्तः। समावेशी च सकारात्मकः समाजः सः समाजः अस्ति यत्र सर्वे जनाः जात्या, वर्णेन, लिङ्गेन, धर्मेण, आर्थिक स्थित्या वा भेदं विना समानं स्थानं प्राप्नुवन्ति, यत्र सर्वे सम्मानपूर्वकं स्वकीय जीवनं निर्वाहयितुं शक्नुवन्ति, यत्र विविधता स्वीकृता च सत्कृता च भवति, सः समाजः समावेशी इति परिभाष्यते। सकारात्मकः समाजः तु सः अस्ति यत्र जनाः अन्येषां कल्याणाय सततं प्रयत्नं कुर्वन्ति, परस्परं सहयोगं ददति, उत्साहं च प्रसारयन्ति। अत्र न केवलं सहिष्णुता अपितु प्रेम, करुणा, समादरश्च दृष्टिगोचरः भवति। सर्वेभ्यः शिक्षा, व्यवसायः, न्यायः च समरूपेण लभ्यते। जनाः परस्परं सहयोगं कुर्वन्ति। एकस्य अपि समस्याः सर्वेषां चिन्तनविषयाः भवन्ति। मतभेदाः, सांस्कृतिक विविधता, व्यक्तिगताः विशेषताः च ससम्मानं स्वीकृताः भवन्ति। समस्याः समाधानैः दृष्ट्वा समाजे च उत्साहकारिणी च उन्नतिकारिणी वृत्तयः वर्धन्ते। कस्यचित् अन्यायः न भवेत्, सर्वे नियमानुसारं समानं व्यवहारं प्राप्नुवन्ति। एते गुणाः यत्र समाजे दृश्यन्ते तत्र समाजः समावेशी च सकारात्मकश्च अस्ति इति कथयितुं शक्यते। समाजे सहयोगस्य किं महत्त्वम् अस्ति? कथं च एषः प्रगत्याः सहायकः भवति? समाजे सहयोगस्य महत्त्वम् अत्यन्तं विशालम् अस्ति, यतः मानवाः सामाजिकाः प्राणिनः सन्ति। ते परस्परं सहयोगं विना न जीवनं सहजं कर्तुं शक्नुवन्ति। सहयोगस्य प्रभावः केवलं व्यक्तिगतं न भवति, अपितु समग्र समाजस्य प्रगत्याः मूलाधारः भवति। सहयोगः समाजे ऐक्यभावं, परस्परं विश्वासं च वर्धयति। अस्मिन् स्थितौ जनाः परस्परं साहाय्यं कुर्वन्ति। यदि सर्वे मिलित्वा सहयोगं कुर्वन्ति तर्हि दुर्बलाः अपि सुरक्षिताः भवन्ति। विश्वबन्धुत्वभावनायाः प्रबलं भवति। दीनदुःखितानां सहायता सहयोग आवश्यकः अस्ति। सहयोगेन जनाः न केवल अन्येषां सहायं कुर्वन्ति, अपितु आत्मोन्नति अपि प्राप्नुवन्ति। परस्परं ज्ञानं विनिमय अनुभवानां साझेदारिणा च सर्वे लाभं प्राप्नुवन्ति।
स्मरणे अस्ति यदा सहयोगेन समाजे महान् परिवर्तनम् अभवत्। आम, इतिहासे असंख्य प्रमाणानि सन्ति यत्र सहयोगेन समाजे महान् परिवर्तनम् अभवत्। केचन उदाहरणानि ददामि। भारतीय स्वतंत्रता संग्रामः, नागरिक समानता अधिकार आंदोलनम, कोविड-19 महामारी मध्ये, हिंद महासागरस्य सुनामी, एते सर्व उदाहरणानि दर्शयन्ति यत् यदि समाजे जनाः एकत्र मिलित्वा सहयोगं कुर्वन्ति तर्हि असाध्यं कार्यमपि साध्यं भवति। किमपि अन्यत् उदाहरणं स्मर्तुं शक्नुमः। अद्यतन काले समाजे का असमानतायाः प्रमुखाः कारणाः सन्ति। एतानि कथं सहयोगेन निवारयितुं शक्यते? अद्यतन काले समाजे असमानतायाः प्रमुखाः कारणाः बहवः सन्ति, किन्तु तेषु मुख्य कारणाः निर्दिश्यन्ते। शैक्षिक विभेदः, आर्थिक विषमता, लिंग संबद्ध भेदभाव, जातीय सांस्कृतिक भेदभाव, प्रौद्योगिकी विकासः, स्वास्थ्य सेवा समस्याः इत्यादि। सहयोगेन एते समस्या निवारितुं शक्यन्ते। सरकारी संस्थाः, स्वयंसेवी संस्थाः इति मिलित्वा निर्धनजनानां शिक्षायाः अवसरं दद्यात्। डिजिटलीकरेण शिक्षा सर्वेषां सुगम कर्तुं शक्यते। सामाजिक जागरण कार्यक्रमाणेन, सामाजिक संवादेन च लोकानां दृष्टिकोण परिवर्तनं संभवं च। सामाजिक सहयोग, एनजीओ, सीएसआर, स्वयंसेवक संघाः च अस्मिन् प्रयासे योगदानं दद्यात्। सहयोगस्य बलं यदि समाजे वर्धते तर्हि प्रतिस्तरे असमानताः शनैः शनैः नष्टं भविष्यति। किं डिजिटल प्रौद्योगिकी सहयोगं समावेशितां च वर्धितुं शक्नोति? आम, डिजिटल प्रौद्योगिकी सहयोगं समावेशितां च वर्धयितुं शक्नोति। आधुनिक युगे तस्याः उपयोगः समाजस्य सर्ववर्गेषु समानाः अवसराः सृजितुं, परस्पर सहयोगं प्रवर्धयितुं च महानं साधनं भवति। संचार साधनस्य वर्धनं डिजिटल माध्यमैः यथा व्हाट्सएप, जूम, गूगल मीट इत्यादिभिः जनाः विश्वव्यापी परस्परं संवादं कुर्वन्ति। वैज्ञानिकाः, चिकित्सकाः, शिक्षकाः च सहकर्मिणः इत्यस्मिन् वैश्विक मञ्चे सहयोगं कुर्वन्ति। सामाजिक माध्यमानां उदाहरणार्थ फेसबुक, ट्विटर, लिंक्डइन, टेलीग्राम, इंस्टाग्राम इत्यादिभिः सामाजिक घटनानां प्रचारः शीघ्रं भवति। दिव्यांगजनानां कृते विशिष्ट सॉफ्टवेयर, कृत्रिम बुद्धिमत्ता आधारित पाठ्य सामग्री च उपयोगिता वर्धयन्ति। डिजिटल प्रौद्योगिकी सहयोगं समावेशितां च अत्यधिक वर्धयितुं शक्नोति, किन्तु यदि सर्वे एतस्याः उचितम् उपयोगं कुर्वन्ति तर्हि सामाजिक विकासः द्रुतं भविष्यति। अस्माकं पाठ्यक्रमे सामाजिक सहयोगस्य समावेशितायाश्च विषये पर्याप्तं ध्यानं दीयते। अस्माकं पाठ्यक्रमे सामाजिक सहयोगस्य समावेशितायाश्च विषये पर्याप्तं ध्यानं दीयते वा इति विचारणीयं विषयम्। इदं शिक्षा संस्थायाः शिक्षणपद्धतेः देशस्य शिक्षानीतिं च आश्रित्य भिन्न भवितुमर्हति। अनेकासु शिक्षण संस्थासु सामाजिक सहयोगस्य नाना विषयः पाठ्यक्रमे अंतर्भूतः अस्ति। उदाहरण रूपेण नागरिक शास्त्रं, नैतिक शिक्षा, स्वैच्छिक सेवा, परियोजना कर्म इत्यादि। किन्तु केचित् शिक्षा संस्थासु सामाजिक सहयोगः केवलं वैकल्पिकः भवति। अयमेव मुख्य विषयो न भवति। समावेशिता अपि शिक्षायाः प्रमुखं तत्त्वं भवितुमर्हति। केषुचित् पाठ्यक्रमेषु विविधता, सामाजिक समरसता, विशेष समर्थानां शिक्षणम् इत्यादयः विषयाः पठ्यन्ते, किन्तु कतिपय शिक्षा संस्थाः एतस्य विशेषं महत्त्वं नास्ति। यद्यपि पाठ्यक्रमेषु सामाजिक सहयोगः समावेशिताश्च चर्चा क्रियते, तथापि व्यवहारिक जीवने तस्य अनुष्ठानं किं पर्यन्तं सफलं भवति इति अपि महत्त्वपूर्ण प्रश्नम्। यदि छात्राः केवलं परीक्षार्थम् एतानि विषयान् पठन्ति किन्तु व्यवहारतः न अनुप्रयुक्ते तर्हि शिक्षायाः लक्ष्यं न सिद्ध्यति।
सामाजिक सहयोगं व्यवहारिक रूपेण शिक्षणं करणीयं। विद्यालयेषु एवं विश्वविद्यालयेषु सेवा आधारित शिक्षणं प्रोत्साहितव्यं कुर्वन्ते। शिक्षकेभ्यः अपि एतासां विषयाणां विषये उचितं प्रशिक्षणं दातव्यम्। सामाजिक सहयोगस्य समावेशितायाश्च विषये पाठ्यक्रमेषु ध्यानं दीयते, किन्तु तत् पर्याप्तम् अस्ति वा इति संशयः। यदि पाठ्यक्रमः केवलं सैद्धान्तिकस्तु भवति किन्तु व्यावहारिक जीवने तस्य अभावः दृश्यते, तर्हि तस्य सुधारम् आवश्यकं भवति। नवयुवानः कथं सामाजिक सहयोगे प्रेरयितुं शक्यन्ते? नवयुवानः सामाजिक सहयोगे प्रेरयितुं विविधैः उपायैः शक्यन्ते। अत्र केचन प्रमुखाः उपायाः निम्नलिखिताः अस्ति। शिक्षणं जागरूकतां च। विद्यालयेषु महाविद्यालयेषु च सामाजिक सेवायाः महत्त्वं पाठ्यक्रमे शामिल्य शिक्षणं दातव्यम्। जागरूकता कार्यक्रमाणि, चर्चासत्राणि, कार्यशालाश्च आयोजनीयाः। प्रसिद्धाः समाजसेवकाः, नेतारः, वैज्ञानिकाश्च यैः समाजसेवा कृता तेषां कथा यवना मध्ये प्रचरणीयाः। नवयुवान् विविधेषु सामाजिक सेवा क्षेत्रेषु यथा स्वच्छता अभियानं, शिक्षा सेवा, वृद्धाश्रम सेवा, पर्यावरण संरक्षणं च भागं ग्रहीतुं प्रेरयितव्या। युवानां प्रियाणि साधनानि यथा फेसबुक, इंस्टाग्राम, यूट्यूब च एतेषु सामाजिक कार्यकरणानां महत्त्वं प्रचारणीयम्। सामाजिक कार्येषु उत्कृष्ट कार्यं कुर्वतां युवानां पुरस्कारेण सम्मानं कृत्वा अन्ये अपि प्रेरयितुं शक्यते। नवयुवानः नेतृत्वं स्वीकर्तुं समर्थाः स्युः इत्यर्थ तेषां साहसम्, आत्मविश्वासं च वर्धयितुं कार्यशालाः आयोजनीयाः। विभिन्नैः संघटनैः नवयुवानां सामाजिक सेवायां सहभागः सुनिश्चितः करणीयः। एते उपायाः अवलम्ब्य नवयुवान् समाज सेवायाम् अधिकं प्रेरयितुं शक्यन्ते। किम् अस्माकं व्यक्तिगत जीवने सहयोग भावनाय अधिकं सन्तोषं सफलता च प्राप्यते? आम्, व्यक्तिगत जीवने सहयोग भावनयाः अधिकं सन्तोषं सफलता च प्राप्यते इति नूनं सत्यम्। सहयोग भावना केवलम् अन्येषु सहायतां करणीयम् इति न, अपितु येषाम् आत्मविकासं, सामाजिक सम्बन्धानां दृढीकरणं, प्रगाढीकरणं च भवति। चिरस्थायी सफलताम् अपितु प्रोत्साहयति। सहयोग भावना यदि वयम् अन्येषां सहायतां कुर्मः तर्हि तेषां कृते स्नेहं, विश्वासं च जनयामः। यः समाजे परस्परं सहयोगं करोति सः अधिकं स्नेहमय संवेदनशीलश्च भवति। यदि वयं कस्यचित् कठिनस्थितौ सहायता दद्मः तर्हि आत्मसन्तोषम् अनुभवामः। अयं भावः मानसिक शान्ति, सन्तोषं च वर्धयति। सहयोग भावना आत्मविश्वासं वर्धयति। अस्माकं मनसि सकारात्मकता च जनयति। सहयोगेन वयम् अन्यैः सह सम्पर्कं स्थापयामः, यः अस्माकं व्यवसाये, कार्ये, जीवनदिशायां च सहायकारः भवति। नेतृत्वे अपि उत्तमः नेता सः भवति यः अन्यान् प्रेरयति, तेषां समस्या शृणोति, सहयोगं च प्रददाति। अस्मिन् प्रकारे कार्ये अपि श्रेष्ठफलानि प्राप्यन्ते। सहयोग भावना आत्मसम्मानं च वर्धयति। आत्मीयानां सह निष्कण्टकं जीवन यापनाय सहायते च। महात्मा गान्धी, नेल्सन मण्डेला, मदर टेरेसा इत्यादयः अस्य सिद्धान्तस्य उत्तमम् उदाहरणं ददाति। ते सर्वे अन्येषां कृते समर्पिताः आसन्, यतः ते महानं सफलतां प्राप्तवन्तः। मनोविज्ञानानुसारं परोपकारशील जनाः अधिकम् आनन्दं, सन्तोषं, दीर्घजीवनं च अनुभवन्ति। यदि कोऽपि स्वसामुदायिके सहयोगं वर्धयितुम् इच्छति तर्हि सः किं प्रथमं कर्तव्यं मन्यते? यः कोऽपि स्वसामुदायिके सहयोगं वर्धयितुम् इच्छति तस्य प्रथमं कर्तव्यं यथासम्भवं स्पष्टं योजना निर्माणं भवति। उदाहरणार्थ, प्रथमं सः स्वसमाजे स्वसमुदायस्य समस्याः
आवश्यकता च ज्ञातुं प्रयत्नं कुर्यात्। स्थानीय नेताः, शिक्षकाः, वृद्धजनाः एवं सामान्यजनाः सह संवादः आवश्यकः। यानि क्षेत्राणि विशेष साहाय्यम् आवश्यकं कुर्वन्ति यथा शिक्षणं, स्वास्थ्य सेवा, पर्यावरण संरक्षणम् इत्यादि, तानि चिन्तयितुम् आवश्यकः। उचित लक्ष्यं निर्धारितव्यम्, अन्येषां प्रेरणा करणीयं, कार्ययोजना निर्माणं, समुदाय सहयोगाय सुबद्ध कार्यक्रम च योजनात् कर्तव्यम्। धन संग्रह, सामग्री संग्रह, स्थान निर्धारणं च कार्यस्य भागः भवति। यदि आवश्यकं चेत् सरकारी संस्थाभिः वा सामाजिक संगठनेभिः सह सहयोग करणीयः। समुदाय सेवा एकं निरन्तरः प्रयासः भवति। केवलम् एकवारं कृतमात्रेण पर्याप्तं न। लघुलक्ष्याणि निश्चित्य क्रमशः कार्यं कर्तव्यम्। सेवायाः प्रभावमापनम्, आवश्यके परिवर्तनं च करणीयम्। सः यः एते सर्वे चरणाः अनुसरति सः नूनं स्वसामुदायिके सहयोग भावनाम् उत्तम प्रकारेण वर्धयितुं शक्नोति। अनुपम दीक्षित महोदयाय स्वस्य ज्ञानम्, अनुभवं, दृष्टिं च अस्माभिः सह विभाज्य धन्यवादः। श्रोतृभ्यः अस्माकं हृदयपूरितं धन्यवादं ये अस्माकं प्रयासं श्रवणाय समर्थनं च दत्तवन्तः। श्री दानिश महाजन महोदया तथा रेडियो उड़ान दलाय विशेषं धन्यवादं येन एषः सन्देशः सर्वत्र प्रसार्यते। वैसे तो आपको हर चीज में प्रोटेक्शन चाहिए। धूप में निकलने से पहले सनस्क्रीन के साथ रेडी रहते हो, क्रिकेट खेलने से पहले नी पैड्स लगा लेते हो और सोने से पहले मच्छरदानी लगा के सोते हो। तो बात जब हाथों के जर्म्स की हो तभी प्रोटेक्शन गायब क्यों? इसलिए सैवलॉन स्वस्थ इंडिया कहता है, अगर जर्म्स और बीमारियों से रखनी हो दूरी, खाने से पहले हैंड वॉश जरूरी।